दशकं 18 पृथुचरितं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यै उपनिहित कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौख्ये मत्तोऽन्यो भुवनपतिर्न कश्चनेदि त्वन्निन्दा वचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खल जनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दधोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदिष्टैः सूताद्यै परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमहयेत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षधा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्थं मुनिनिवहं हितानिशंसन् ऐच्छिष्टा सनकमुखान् मुनीन् पुरस्ताद् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्दसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।